ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया दयया विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः भाद्रपदमासे कृष्णपक्षे अष्टम्यां मन्दवासरे एतदनुसारम् अक्टोबर् मासस्य सप्तमे दिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं स्वजीवनं धन्यं कर्तुं सद्ग्रन्थं प्रविशामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः कथयन्ति इदं सम्पूर्णमपि विश्वं सम्पूर्णमपि जगत् यदि केनचित् नाम्ना अवगन्तुं शक्यते चेत् तन्नाम अस्ति ब्रह्म। यदि सत्यं भवेद्विश्वं सुषुप्ता उपलभ्यतां यन्नोपलभ्यते किञ्चिदतो सत्स्वप्नवन्मृषा। एतादृशः अग्रिमः एकः श्लोकः अस्ति यत्र यदि सत्यं भवेत् विश्वं सुषुप्तौ उपलभ्यतां यत् न उपलभ्यते किञ्चित् अतः असत् स्वप्नवत् मृषा इति पदच्छेदः। इदानीमत्र भगवत्पादाः समाधानं यच्छन्ति। कस्य विषयस्य? यदि वयं सम्पूर्णं विश्वं सम्पूर्णं जगत् सत्यमस्ति, सत्यरूपेण जगतः स्वीकृतिं कुर्मः चेत् का विप्रतिपत्तिः, का हानिः, किम् आवरणं, का बाधा, किं कष्टं, कः तर्कः, एतस्य समाधानम् एतस्मिन् श्लोके अनुष्टुप् छन्दसि प्रदत्तं वर्तते। यदि सत्यं भवेद्विश्वं, यदि एकवारम् एतद्विश्वं सत्यमस्ति इति अस्माभिः प्रतीयते, अनुभूयते, उच्यते, प्रतिपाद्यते, निगद्यते, बोध्यते, उपस्थाप्यते चेत् अत्र काचित् हानिः। तत्र प्रथमः तर्कः प्रदत्तः, न तु तर्कः अपि तु समाधानं प्रदत्तम्। यत् सत्यम् अस्ति तस्य प्रतीतिः सर्वासु अवस्थासु भवति।
चतस्रः अवस्थाः सन्ति। कुत्रचित् तिस्रः अवस्थाः सन्ति इति उक्तम्। जागृत अवस्था, स्वप्नावस्था, सुषुप्त्यावस्था, तुरीयावस्था। तर्हि सर्वासु अवस्थासु यस्य प्रतीतिः भवति तत् सत्यमस्ति, किन्तु सुषुप्तावस्थायां जगतः प्रतीतिः न भवति इति कृत्वा जगत् सत्यं वक्तुं न शक्यते। एकः तर्कः। इदमेकम् उत्तमं समाधानम्। सुषुप्तौ उपलभ्यताम्। यदि जगत् सत्यमस्ति चेत् सुषुप्त्यावस्थायामपि तस्य सत्ता भवतु। उपलभ्यताम् इति अत्र उक्तम्। तस्य प्राप्तिः, उपलब्धिः आवश्यकी वर्तते। यत् सुषुप्त्यावस्थायामपि आत्मा सुषुप्त्यावस्थायां भवति, आत्मा तुरीयावस्थायां भवति, आत्मा स्वप्नावस्थायां भवति, जागृतावस्थायां भवति, किन्तु जगत् सुषुप्त्यावस्थायां न भवति। यदि जगत् सत्यमस्ति चेत् सुषुप्त्यावस्थायामपि तस्य जगतः उपस्थितिः, प्रतीतिः, उपलब्धिः भवितुमर्हति, किन्तु न उपलभ्यते। अस्माकं सर्वेषाम् अयम् एकः समानः अनुभवः। यः विवेकचूडामणिं शृणोति, यः विवेकचूडामणिं पठति वा यः विवेकचूडामणिं न पठति, न शृणोति, एतेषां सर्वेषामपि एकः अनुभवः समानः अस्ति, यत् सुषुप्त्यावस्थायां जगतः प्रतीतिः न भवति, उपलब्धिः नास्ति। अतः एतस्मात् कारणात् इदं जगत् असत् अस्ति। सद् अस्ति इति न, असद् अस्ति। कया रीत्या? स्वप्नवत्। स्वप्नावस्थायां यदृश्यं दृष्टं जागृतावस्थायां कश्चिदागत्य न वदति यत् स्वप्नावस्थायां यदृश्यं दृष्टं तत् दृश्यम् असत्यमस्ति इति कश्चिदागत्य न वदति। तथापि जागृतावस्थायाम् अस्माकं सर्वेषाम् अयं समानानुभवः यत् स्वप्नः यः विलोकितः सः स्वप्नः मिथ्या आसीत्। तस्य स्वप्नस्य सत्ता जागृतावस्थायां न भवति। स्वप्नः स्वप्नावस्थायाम् एव भवति। कश्चित् विचारयति यत् स्वप्नावस्थायाम् अहं कुत्रचित् विदेशे आसम्, जागृतावस्थायां यदा आगच्छति चेत् अन्यः कश्चित् न कथयति, अयं न पृच्छति अहं कुत्र अस्मि, अन्यः न कथयति त्वं स्वदेशे स्वगृहे एव असि, तथापि सः विचारयति स्वप्नावस्थायां मया यद् विलोकितं तद् मिथ्या आसीत्, तद् असत्यमासीत्। जागृतावस्थायां साक्षात् तत्क्षणम् अनुक्षणमेव ज्ञानं भवति यदहम् अत्रैव अस्मि। विदेशे अहम् आसम् इति एकः स्वप्नः आसीत्, किन्तु अहम् अत्रैव अस्मि। तर्हि अत्र द्वयोः अवस्थयोः उल्लेखः कृतः वर्तते। अयं महत्त्वपूर्णः सिद्धान्तः अस्ति। अत्र ज्ञातुम् अयम् अवसरः अस्ति। यदि जगत् सत्यम् अस्ति चेत् स्वप्नावस्थायां यथा सर्वं मिथ्या प्रतीयते तद्वत्, किन्तु अत्र भगवत्पादैः किम् उक्तं? सुषुप्त्यावस्था अपि अत्र दर्शिता, एवं च स्वप्नवत् मृषा एतदपि उक्तं। मृषा इति अव्ययपदमस्ति। मृषा नाम असत्, असत्यं, मिथ्या, भ्रान्तिः, भ्रमः अस्ति। तर्हि यथा सुषुप्त्यावस्थायां विश्वस्य जगतः सत्ता नास्ति, अनुभूतिः नास्ति, प्रतीतिः नास्ति, उपलब्धिः नास्ति, तद्वत् स्वप्नावस्थायां स्वप्नस्य यथा सत्ता अस्ति तद्वदेव विश्वस्य सत्ता, जगतः सत्ता अस्ति। तर्हि स्वप्नावस्थायाम् अस्माभिः यः स्वप्नः विलोकितः तस्य स्वप्नस्य आयुः दीर्घं नास्ति, तद्वत् एतस्य जगतः अपि आयुः दीर्घं नास्ति। दीर्घं नास्ति नाम प्रलयकालः निर्धारितः वर्तते, बहु दूरे अस्ति। वर्षाणां गणना क्रियते चेत् एकस्य कलियुगस्य एव आयुः अस्ति 32,000,400,000 वर्षाणि सन्ति। तथापि आयुः निर्धारितम् अस्ति, अतः एतस्य जगतः प्रलयः निश्चितः वर्तते। परब्रह्मणः परमात्मनः प्रलयः निश्चितः नास्ति। यस्य भ्रूभङ्गमात्रेण प्रलयः भवति,
येन इदं जगत् निर्मितं तस्य जगतः प्रलयः अस्ति, किन्तु तस्य प्रलयः नास्ति येन इदं जगत् निर्मितम्। येन इदं जगत् निर्मितं तस्य प्रलयः नास्ति, किन्तु यद् निर्मितं तस्य प्रलयः अस्ति, तस्य आयुः निश्चितमस्ति। भवतु कालगणनानुगुणं वर्षानुगुणं संख्या दृष्ट्या कदाचित् इयं दीर्घा संख्या अस्ति। 32,000,400,000 परिमितानि वर्षाणि सन्ति। तर्हि अस्माकम् आयुः 100 वर्षात्मकं कलियुगे शास्त्रैः निर्दिष्टं वर्तते, कल्पितमस्ति। ततः अस्माभिः विचार्यते बहु वर्षाणि सन्ति, किन्तु एतानि सर्वाण्यपि वर्षाणि एकवारं तु पूर्णतां गमिष्यति एव। यदि सतयुगस्य परिसमाप्तिः जाता, त्रेतायुगस्य परिसमाप्तिः जाता, द्वापरयुगस्य परिसमाप्तिः जाता चेत् कलियुगस्यापि परिसमाप्तिस्तु एकवारं भविष्यत्येव। अतः यदा युगपरिवर्तनं भवति तत्पूर्वम् एकवारं प्रलयः भवति। श्रीमद्भागवत महापुराणे 12 स्कन्धे चतुर्विधः प्रलयः इति तत्र निर्दिष्टं वर्तते। नित्यप्रलयः, नैमित्तिकप्रलयः, आत्यन्तिकप्रलयः, प्राकृतिकप्रलयः इति 4 प्रलयाः सन्ति। तर्हि प्रलयस्तु अस्त्येव। यस्य प्रलयः अस्ति तस्य अर्थः भवति तस्य दीर्घा सत्ता नास्ति, शाश्वतरूपेण सत्ता नास्ति, तस्यैव प्रलयः भवति। अस्माभिः कदापि शास्त्रेषु एतादृशं पठितं, महापुरुषे एतादृशम् उक्तं स्यात्, तादृशम् अस्माभिः श्रुतं यत् येन जगत् निर्मितं जगता सह तस्यापि प्रलयः जातः। एतादृशम् अस्माभिः कदापि श्रुतं न। परमात्मनः भ्रूभङ्गकटाक्षमात्रेण प्रलयः भवति, स तु एवमेव तिष्ठति। जगतः शुश्रूषा भवति वा जगतः पालनेच्छा भवति वा जगतः संहारेच्छा भवति, संसृतिः भवति। सर्वासु अवस्थासु ब्रह्मणः सत्ता अस्ति, किन्तु जगतः सत्ता नास्ति। कारणं यदि मानवः एतस्मिन् विषये किमपि ज्ञातुम् इच्छति चेत् तेन किं ज्ञेयं भवति? यथा स्वप्नावस्थायां जगतः सत्ता न प्रतीयते चेत् मया इदं स्वीकर्तव्यं भवति यत् जगत् शाश्वत नास्ति। यदा अहं निद्रावस्थायां भवामि तदा जगतः सत्ता नास्ति। निद्रावस्थां त्यजामि, जागृतावस्थां प्राप्नोमि, तदानीं स्वप्नवत् सर्वं प्रतीयते। तर्हि प्राप्ते सति जगति अस्माकम् उपस्थितिः अस्ति, तथापि इदं जगत् नैरन्तर्येण चिरन्तनं नास्ति। अतः अत्र उक्तं यन्नोपलभ्यते किञ्चिदतो स्वप्नवन्मृषा। इदं जगत् स्वप्नवत् अस्ति। अस्माभिः यदा निद्रा लभ्यते तदानीं निद्रायां स्वप्नः आगच्छति, किन्तु इदं जगत् जागृतावस्थायामपि स्वप्नवद् अस्ति इति अत्र कथनस्य तात्पर्यम्। पुनरेकवारं, यदा अस्माभिः निद्रा लभ्यते वा निद्रां प्राप्तुं गम्यते तत्र कालक्रमेण इयमपि एका अवस्था आगच्छति। अतः स्वप्नः आगच्छति वा स्वप्नाः आगच्छन्ति। तर्हि निद्रायां, निद्रावस्थायां वा सुषुप्त्यावस्थायां स्वप्नः आगच्छति, तद्वत् इदं जगत् जागृतावस्थायाः स्वप्नः अस्ति। स्वप्नवत् जगत् इति वक्तुं शक्यते। इदं जगत् स्वप्नवत् अस्ति। अतः एतस्य जगतः बहु विचारः न कर्तव्यः। यथा स्वप्नावस्थायां स्वप्नः विलोकितः, जागृतावस्था प्राप्ता, अस्माभिः स्वतः एव ज्ञानं लब्धं यद् मया यः स्वप्नः विलोकितः सः स्वप्नः मिथ्या आसीत्। साक्षात् ज्ञानं भवति। पश्चात् तस्मिन् स्वप्ने अधिकः विचारः न भवति, अधिकः कालः तत्र न गच्छति। अस्माभिः विचार्यते स्वप्नः आसीत्, भवतु अहं स्वप्ने सुखी आसं वा दुःखी आसं, किन्तु स्वप्नः आसीत्। पश्चात् स्वप्ने अस्माभिः अधिकः विचारः न क्रियते यद् एतादृश आसीत्। सुखस्य स्वप्नः भवति चेत् पुनः सम्पूर्णोऽपि दिवसः तत्र अधिकमात्रायां तत्र विचारणे एव कालः गच्छति, एतादृशं न भवति। यदि अस्माभिः स्वप्ने दुःखं प्राप्तं चेत् पुनः जागृतावस्थायां तस्य दुःखस्य
अधिकः विचारः अस्माभिः न क्रियते। ज्ञात्वा उत्थाय एव ज्ञानं भवति, स्वप्नः आसीत् मिथ्या अस्ति, अधिकः तत्र विचारस्य आवश्यकता नास्ति। तद्वत् जाग्रतावस्थायाम् अपि यदि मनुष्यः एकवारं विचारयति यद् इदं जगत् स्वप्नः, अत्र उक्तं भगवत्पादैः उक्तं पश्चात् अस्माभिः विचारः कर्तव्यः भवति, किम् न विचारः कर्तव्यः भवति। महापुरुषाः यस्मिन् विषये एकवारं विचारयन्ति तस्मिन् विषये पुनः अस्माभिः अधिकः विचारः न कर्तव्यः। ते एव अधिकं विचारं कुर्वन्ति, ये तथा विचारयन्ति अयं महापुरुषः अस्ति किन्तु तस्मात् अपि अधिकः अहं बुद्धिमान् अस्मि चेत् अधिकः विचारः कर्तव्यः। अयं तु मम सिद्धान्तः। भगवत्पादाः बुद्धिमन्तः सन्ति, तेभ्यः अधिका बुद्धिः मयि नास्ति इति कृत्वा तैः यदुक्तं तद्मया प्रेम्णा स्वीकर्तव्यमेव वर्तते। पुनः तस्मिन् विषये अधिकः विचारस्य आवश्यकता नास्ति। अतः अहं तत्र अधिकं न विचारयामि। महापुरुषाणाम् अयं सिद्धान्तः, महापुरुषाणाम् अयं नियमः, महापुरुषाणाम् अयं निष्कर्षः, महापुरुषाणाम् इदं चिन्तनम् इति कृत्वा अहम् एतत् स्वीकरोमि। भगवत्पादैः उक्तं यत् जागृतावस्थायामपि अस्माभिः एतस्य जगतः स्वप्नवद् विचारः कर्तव्यः चेत् स्वप्नवद् एव विचारः कर्तव्यः भवति। अधिकः तत्र विचारः नावश्यकः अस्ति। तर्हि निद्रावस्थायां सुषुप्त्यावस्थायां किमर्थम् इदं जगत् मिथ्या अस्ति, किमर्थम् इदं जगत् असत्यम् अस्ति, तस्य एकं कारणं दत्तम्। तत् कारणं तादृशम् अस्ति यत् कारणम् अवगन्तुं शक्यते। किं कारणं तत्? तर्हि तत् कारणमस्ति सुषुप्त्यावस्थायां जगतः सत्ता अनुभूयते, प्रतीयते, उत्तरमागमिष्यति न। तर्हि यत् शाश्वत अस्ति, सनातन रूपेण अस्ति, तस्य तु प्रतीतिः सर्वासु अवस्थासु भवति। तर्हि एतस्य जगतः प्रतीतिः सुषुप्त्यावस्थायां किमर्थं न भवति? भगवत्पादाः कथयन्ति। अहं साक्षात् पृच्छामि एव, भवान् एव कथयतु, त्वमेव वद, सुषुप्त्यावस्थायां त्वया कदापि जगतः अनुभूतिः कृता, जगतः सत्ता त्वया विलोकिता, जगत् अनुभूतम्? अस्माकं सर्वेषामपि एकमेव उत्तरं वर्तते, न। तर्हि कया रीत्या इदं जगत् सत्यं प्रतीयते, वक्तुं शक्यते? नास्ति, जगतः सत्ता नास्ति। तर्हि जाग्रतावस्थायां यः पूर्णरूपेण जागृतः अस्ति स एव अमुं सिद्धान्तं ज्ञातुं शक्नोति। समेषाम् अत्र सामर्थ्यं नास्ति, स्वीकुर्वन्ति, किन्तु अस्माभिः एतस्मिन् विषये अधिकः विचारः कर्तव्यः भवति। अधिकः विचारः कर्तव्यः नाम वारं वारं विचारः कर्तव्यः, नान्यथा किं भवति? तत्र जगत् सत्यमस्ति इति अस्माभिः प्रतीयते, तथा नास्ति। अत्र उक्तं यदि सत्यं भवेद् विश्वम्, अत्र विश्वं नाम जगत्, यदि इदं जगत् सत्यमस्ति चेत् सुषुप्तावुपलभ्यताम्, सुषुप्त्यावस्थायामपि अस्य उपलब्धिः भवतु न भवति। यन्नोपलभ्यते, यदि न उपलभ्यते, भगवत्पादाः कथयन्ति यदा अहं सुषुप्त्यावस्थायां भवामि तदानीं जगतः अनुभूतिः न भवति। यदि त्वं सुषुप्तावस्थायाम् असि, एवं च यदि त्वया एतस्य जगतः अनुभूतिः क्रियते चेद् वद। मया तु नानुभूतमिदं जगत् सुषुप्त्यावस्थायां, पश्चात् मया ज्ञातम् इदं जगत् तु स्वप्नवद् अस्ति, मृषा अस्ति, मिथ्या अस्ति, भ्रान्तिः अस्ति, भ्रमः अस्ति, निरर्थकम् अस्ति, सत्ता नास्ति। एतस्य जगतः तुलना ब्रह्मणा सह कदापि कर्तुं न शक्यते। ब्रह्मतत्त्वेन साकम् एतस्य जगतः तुलना असम्भवा, अशक्या, निरर्थका वर्तते। ब्रह्मतत्त्वम् अनुपमम् अस्ति। एवं च एतस्मै जगते उपमा दीयते, ब्रह्मणे उपमा न दीयते। तर्हि किञ्चित् अत्र उक्तं वर्तते यद् असत्यवत् वा असत् स्वप्नवन्मृषा, इदं जगत् असत् इति अत्र उक्तम्। भगवत्पादैः यः विचारः अग्रिमे श्लोके प्रदत्तः तस्यैव विचारस्य पुष्टिं कर्तुम् इमानि उदाहरणानि, अयं च सिद्धान्तः, इमे च श्लोकाः सन्ति। अतः अस्माभिः इदं ज्ञेयं वर्तते यत् यदि सत्यं भवेद् विश्वं
वित्तावुपलभ्यताम् यन्नोपलभ्यते किञ्चिदतो सत्स्वप्नवन्मृषा। अनुष्टुप् छन्दसि अयं श्लोकः। यदि इदं जगत् सत्यमस्ति चेत् सत्यस्य किं लक्षणं? त्रिकालाबाधितं सत्यम्। त्रिषु कालेषु एतस्य सत्ता भवति। यस्य त्रिषु कालेषु सत्ता वर्तते तत् सत्यम् अस्ति। जगतः सत्ता नास्ति। पूर्वमपि जगत् नासीत्, वर्तमान काले अस्ति, भविष्यत् काले पुनः इदं जगत् न भविष्यति। परमात्मनः एकं नाम वर्तते अनन्तः। अनन्तः नास्ति अन्तः, नास्ति आदिभागः यस्य। श्रीमद्भागवत महापुराणे अयं सिद्धान्तः बहुधा वर्णितः वर्तते। तर्हि उक्तं तत्र परमात्मनः आदिभागः अपि नास्ति। यस्य आदिभागः नास्ति चेत् मध्यभागः कथम् आगन्तुं शक्नोति? मध्यभागः नास्ति चेत् अन्तिमो भागः अपि नास्ति इति कृत्वा परमात्मा अनन्तः अस्ति। तर्हि त्रिषु कालेषु एतस्य सत्ता नास्ति, एकं कारणं। द्वितीयं, यत् परिवर्तनशीलम् अस्ति तत् कदापि सत्यं भवितुं नार्हति। अपरिवर्तनशीलं सत्यं भवति। सत्यं सदा सर्वदा अपरिवर्तनशीलं भवति। सत्ये कदापि परिवर्तनं कर्तुं न शक्यते। उदाहरणं प्रसिद्धम् अस्माभिः ज्ञातम्। सूर्यः पूर्वस्यां दिशि उदेति, उदयाचलं प्राप्नोति। सत्यम्। एतस्मिन् सत्ये परिवर्तनं कर्तुं शक्यते? न शक्यते। चन्द्रः शीतलतां यच्छति, एतत् सत्यम्। कीदृशं सत्यम्? अपरिवर्तनशीलं सत्यम्। श्रीमद्भगवद्गीतायां 15 तस्मिन् अध्याये भगवता उक्तमस्ति, पुष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मकः। सोमो भूत्वा नाम चन्द्रः भूत्वा अहं पुष्णामि चौषधिः सर्वा, पुष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मकः। सर्वाः अपि औषधिः अहं सोमो भूत्वा पुष्णामि। तत्र औषधीषु यः रसः येन प्रपूरितः सः चन्द्रः अस्ति। भगवता द्वापरयुगे कुरुक्षेत्रे अर्जुनाय इदं तत्त्वं श्रावितं, कथितम्। एतत् सत्यमस्ति? सत्यमस्ति। तर्हि अत्र परिवर्तनं कर्तुं शक्यते? न शक्यते। त्रेतायुगे भवतु चन्द्रेण सर्वाः अपि औषध्यः वा औषधिः पुष्टाः, किन्तु इदानीम् अत्र परिवर्तनं भवतु, अत्र अपडेट वर्जन भवतु, नास्ति। भगवतः यद्यद् कार्यमस्ति, भगवतः याः लीलाः सन्ति, भगवतः ये प्रसङ्गाः सन्ति, भगवतः यद् माधुर्यमस्ति तत् सर्वमपि निखिलमपि अपरिवर्तनशीलं वर्तते। कारणं सत्यमस्ति, ब्रह्म अस्ति, ब्रह्म सत्यं, जगन्मिथ्या। अयमेव सिद्धान्तः अस्माभिः रक्षणीयः वर्तते। एतस्य सिद्धान्तस्यैव स्पष्टता अत्र एतेषु श्लोकेषु कृता वर्तते। तर्हि सत्यम् अपरिवर्तनशीलं भवति, असत्यं परिवर्तनशीलं भवति। यत्र परिवर्तनं भवति तदसत्यं, यत्र परिवर्तनं न भवति तत् सत्यं। तर्हि इदं सत्यम्। अतः सत्यस्य प्रथमं लक्षणमस्ति त्रिकालाबाधितं सत्यं। द्वितीयम् अपरिवर्तनशीलं सत्यं, यत्र परिवर्तनं कर्तुं न शक्यते। युगानां यः क्रमः निर्धारितः वर्तते, कृतियुगं, त्रेतायुगं, द्वापरयुगं, कलियुगं, पुनः कृतियुगं, पश्चात् तथा न भवति। इदानीं द्वितीयवारं द्वितीययुगत्वेन द्वापरयुगः युगं भवतु एवं तृतीयक्रमे त्रेतायुगं भवतु। युगशब्द पुल्लिङ्गेऽपि अस्ति, नपुंसकलिङ्गेऽपि अस्ति। श्रीमद्भागवत महापुराणे विविध रूपेण एतस्य प्रयोगः कृतः वर्तते। अतः युगः युगौ युगाः एवमपि रूपाणि भवन्ति, युगं युगे युगानि एवमपि रूपाणि भवन्ति। तर्हि अपरिवर्तनशीलं वर्तते। अतः इदं जगत् कीदृशं? तर्हि इदं जगत् परिवर्तनशीलं। प्रतिदिनम् अस्माभिः परिवर्तनम् अवलोक्यते। कुत्रचित् अस्माभिः जगत् इत्यस्य शब्दस्य स्थाने संसारः इति शब्दः स्थाप्यते। संसारः परिवर्तनशीलः अस्ति। परिवर्तनमिति संसारस्य नियमः। प्रसिद्धं वाक्यं गुर्जरभाषायां प्रायः जनाः समये समये वदन्ति। परिवर्तनम् इति संसारस्य नियमः।
तर्हि यत्र परिवर्तनम् आगच्छति तत् परिवर्तनं नाम असत्यम्। यस्मिन् परिवर्तनम् आगच्छति, भगवती कदापि परिवर्तनं नागच्छति, ईश्वर्य कदापि परिवर्तनं नागच्छति, ब्रह्मणि कदापि परिवर्तनं नागच्छति, विभौ कदापि परिवर्तनं नागच्छति, परमात्मनि कदापि परिवर्तनं नागच्छति। कारणं नाम्ना कदाचित् परिवर्तनम् आगच्छति। ब्रह्म शब्द अस्माभिः प्रयुक्तः, विभु शब्द अस्माभिः प्रयुक्तः, ईश्वर शब्दः प्रयुक्तः, परमात्मा शब्दः प्रयुक्तः। तर्हि तत्र शब्देषु परिवर्तनम् अस्ति, किन्तु तेषु शब्देषु यस्य उल्लेखः अस्ति तस्मिन् एकं क्षणिकमपि परिवर्तनं नास्ति। तत्र परिवर्तनं नास्ति, अपरिवर्तनशीलः। तर्हि परमात्मा अपरिवर्तनशीलः वर्तते, तत्र परिवर्तनं नास्ति। अतः अस्माभिः एतस्मिन् सन्दर्भे विचारः कर्तव्यः भवति यत् किं तर्हि उक्तम् इदं जगत् कीदृशमस्ति, तर्हि परिवर्तनशीलम् अस्ति। त्रिकालाबाधितं सत्यं, किन्तु यत्र त्रिकालाबाधितं सत्यं न, जगतः तु नियमः वर्तते, अत्र तु त्रयाणामपि कालानां बाधः वर्तते, बाधा अस्ति। कालो जगद्भक्षकः, कालः एकः तादृशः महापुरुषः अस्ति, सम्पूर्णस्य जगतः भक्षणं कर्तुं शक्नोति। भगवत्पादाः पुनः कथयन्ति कालो जगद्भक्षकः, सम्पूर्णस्य एतस्य जगतः भक्षणं कालः करोति। एवं तु परमात्मा तु महाकालः अस्ति इति कृत्वा कालः कलयतामहम् इति भगवता भगवद्गीतायाम् उक्तं 10मे अध्याये। कालगणना भवति, तर्हि जगतः सत्ता अस्ति कियत् कालपर्यन्तं, यावत् कालपर्यन्तं कालगणना अस्ति। कालस्य एका परिसमाप्तिः भवति, क्षणात् आरभ्य युगपर्यन्तं विभाजनं कृतं वर्तते, कालविभाजनम्। अस्माभिः पुनः भूतकालरूपेण, वर्तमानकालरूपेण, भविष्यकालरूपेण त्रिधा विभाजनं क्रियते, किन्तु क्षणं, निमेषः, घटिका, होरा, वासरः, पक्षः, मासः, उत्तरायणं, दक्षिणायनम्, एवं प्रकारेण यद् अत्र विभाजनं कृतमस्ति तद् विभाजनं कस्य अस्ति, कालस्य विभाजनम् अस्ति। एवं च कालस्य विभाजनं यदा पूर्णतां गच्छति चेत् एतस्य जगतः आयुः परिपूर्णं भवति, पश्चात् जगतः सत्ता न भवति। तर्हि एकः निर्धारितः कालः अस्ति जगतः, सः कालः यदा पूर्णः भवति चेत् जगत् अपि पूर्णं भवति, पुनः नवीनरूपेण इदं जगत् आगच्छति। अतः जगत् परिवर्तनशीलमस्ति इति कथनस्य तात्पर्यं। यत् परिवर्तनशीलमस्ति तद् असत्यमस्ति। सुवर्णमस्ति, सुवर्णं, तर्हि सुवर्णात् अस्माभिः एकम् आभूषणं निर्मितं। किम् आभूषणं निर्मितं? कर्णस्य एकम् आभूषणं निर्मितं। पश्चात् अस्माभिः विचारितम्, इदानीम् एतत् कर्णस्य यद् आभूषणम् अस्ति तद् आभूषणम् इदानीम् अपेक्षितं नास्ति, अतः अस्माभिः पुनः तत्र सुवर्णकाराय तत् सुवर्णं प्रदत्तम्। इदानीम् अस्माभिः उक्तम् एकं कार्यं करोतु, एतस्य कर्णस्य यद् आभूषणम् अस्ति, सुवर्णम् अस्ति, एतस्य कर्णस्य यदस्ति मिलित्वा एकम् आभूषणं कण्ठस्य इदानीं भवतु। तर्हि अत्र यद् आभूषणम् आसीत् तस्मिन् आभूषणे अत्र परिवर्तनम् आगतं, पश्चात् अस्माभिः तस्मात् एव आभूषणात् अन्यस्य स्थानस्य आभूषणं निर्मितम्, अतः तत्र परिवर्तनम् आगतम्। अत्र अस्माभिः इदम् एकं ज्ञेयम्, अद्य अस्माकं चिन्तनस्य विषयः कः? तर्हि अद्य अस्माकं चिन्तनस्य एकः विषयः, यत्र परिवर्तनम् आगच्छति तदसत्यम्। तर्हि सुवर्णमपि सत्यं नास्ति इति कृत्वा सुवर्णे कलः, सुवर्णे कलिवासः, कलेः आयुः निर्धारितमस्ति इति कृत्वा तत्र अधिकः विचारस्य आवश्यकता नास्ति, किन्तु चिन्तनं तस्य कर्तव्यं। कुत्र कुत्र परिवर्तनम् आगच्छति? अहं समुद्रं पश्यामि, किन्तु समुद्रे कदापि अस्माभिः परिवर्तनं न अवलोकितम्। परिवर्तनं नाम पूर्णिमायाम् एकं दृश्यम् अनुभूयते, अमावास्याम् एकं दृश्यम् अनुभूयते, अन्येषु दिवसेषु समानरूपेण समुद्रस्य तरङ्गाः चलन्ति। सत्युगे यः समुद्रः आसीत्, त्रेतायुगे यः समुद्रः आसीत्, द्वापरयुगे यः समुद्रः आसीत्, तस्य कलेवरं समानमेव अनुभूयते, तत्र परिवर्तनं न अनुभूयते। परमात्मनः एका विभूतिः अस्ति, सरसामस्मि सागरः, भगवता उक्तं वर्तते, यत् जलप्रवाहेषु अहं समुद्रः, अहं सागरः।
तर्हि आभूषणे अस्माभिः परिवर्तनं विलोकितं, किन्तु सुवर्णे परिवर्तनम् आगतम्, अर्थात् आभूषणं निर्मितम्। यत्र परिवर्तनम् अस्ति तद् सत्यमस्ति, यत्र परिवर्तनं नास्ति तत् सत्यमस्ति। सदा सर्वदा एकस्यामेव अवस्थायां भवति, अपरिवर्तनशीलत्वं यत्र अनुभूयते। तर्हि अयं जीवः, अयम् आत्मा परमात्मनः अंशः अस्ति इति कृत्वा पुरा काले यादृशः अयम् आत्मा आसीत्, शास्त्रेषु यादृशः आत्मा वर्णितः वर्तते, तादृश एव आत्मा वर्तमानकाले मयि अस्ति। भवतु शास्त्राणां रचना भिन्ने काले जाता वर्तते। कल्पे कल्पे सृजत् प्रभुः इति भगवतः वेदव्यासस्य वचनं वर्तते। 28 व्यासाः सन्ति। तैः व्यासैः यस्मिन् यस्मिन् शास्त्रे, यस्मिन् यस्मिन् पुराणे, यस्मिन् यस्मिन् ग्रन्थे यादृशस्य आत्मनः वर्णनं कृतमस्ति, तादृशः आत्मा इदानीमपि अस्माभिः अनुभूयते। कारणं तस्मिन् आत्मनि परिवर्तनं नागतम्। परिवर्तनं शरीरे आगच्छति, आत्मनि नागच्छति इति कृत्वा शरीरे परिवर्तनं विलोकितम्। एतस्य अर्थः भवति शरीरम् असत्यम्। आत्मनि परिवर्तनं न विलोकितम् इति कृत्वा आत्मा अपरिवर्तनशीलः सत्यः। यत्र परिवर्तनम् अनुभूयते तदसत्यम्, यत्र परिवर्तनं नानुभूयते, यत्र परिवर्तनस्य अवकाशः एव नास्ति तत् सत्यम्। अतः सत्यस्य असत्यस्यापि इयं व्याख्या, जगतः ब्रह्मणः अपि इयं व्याख्या। त्रिकालाबाधितं यदस्ति तत् सत्यमस्ति, त्रिकालाबाधितं तत्त्वं यदस्ति तत् ब्रह्म तत्त्वम् अस्ति। इदं जगत् कालबाधितं वर्तते, अतः असत्यमस्ति। तर्हि सत्यस्य असत्यस्य इत्यनयोः यदि अस्माभिः विचारः करणीयः अस्ति, ब्रह्म जगत् रूपेण यदि विचारः कर्तव्यः भवति चेत् अस्माभिः ज्ञातमासीत् नाम रूपात्मकं जगत्। यत्र यत्र भवतु परमात्मनः अपि नाम अस्ति, जगतः अपि नाम अस्ति, किन्तु परमात्मनः यत् नाम अस्ति तद् गुणकर्माधारेण नाम अस्ति। एवं च जगतः अस्माभिः विविधानां पदार्थानां यानि नामानि श्रुतानि सन्ति, अस्माभिः न दत्तानि सन्ति। कोऽपि तथा वक्तुं न शक्यते यदि एतस्य पदार्थस्य नामकरणं मया कृतं, पूर्वम् आसीदेव, त्वया पुनः तत् स्मारितम्। अतः नाम रूपात्मकं जगत्। यदि एकवारं तस्मात् पदार्थात् नामग्रहणं क्रियते, पुनः रूपग्रहणं क्रियते, पश्चात् यदवशिष्यते तद् ब्रह्मतत्त्वम् अस्ति। यावत् कालपर्यन्तं नाम्ना सह रूपेण सह बन्धनम् अस्ति तावत् कालपर्यन्तं जगत्, किन्तु नाम रूपे त्यक्त्वा अन्तिमं यत् तत्त्वम् अवशिष्यते तस्य विचारः क्रियते चेत् तद् ब्रह्मतत्त्वम्। अतः अद्य अस्माकं चिन्तनस्य अयमेव विषयः यत् इदं जगत् जागृतावस्थायां यादृशं प्रतीयते तादृशमेव स्वप्नावस्थायां न प्रतीयते। यादृशम् इदं जगत् स्वप्नावस्थायां प्रतीयते तादृशम् इदं जगत् सुषुप्त्यावस्थायां न प्रतीयते। तादृशं न, सुषुप्त्यावस्थायां तु जगत् एव न प्रतीयते, जागृतावस्थायां प्रतीयते। अस्माभिः अवलोक्यते यत् सम्पूर्णं जगत् अहं पश्यामि, उत्तमम् अस्ति, उत्तमा इयं रचना, अद्भुता इयं रचना, कीदृशं सर्जनं वर्तते परमात्मनः। किन्तु एतत् सम्पूर्णमपि सर्जनं पुनः स्वप्नावस्थायां तेनैव रूपेण नागच्छति, तत्रापि परिवर्तनं भवति। अतः जागृतावस्थायां यः स्वप्नः विलोकितः, जागृतावस्थायां यत् जगत् अस्माभिः दृष्टं तदेव जगत्, तादृशमेव जगत् पुनः स्वप्नावस्थायां न अवलोक्यते। पुनः तदेव जगत् सुषुप्त्यावस्थायां तु नैव अनुभूयते, सत्ता एव नास्ति सुषुप्त्यावस्थायां जगतः। तर्हि कया रीत्या इदं जगत् ब्रह्मतत्त्वं भवितुमर्हति, भवितुं नार्हति इति इदं कथनस्य तात्पर्यमस्ति। अतः इदं जगत् असत् अस्ति, भ्रमत्वात् अस्माभिः तत्र सत्यत्वम् आरोपितम् अस्ति, तत्र सत्यत्वं नास्ति, किन्तु इदं जगत् सत्यम् इति अस्माकम् आरोपः। वयं सुखम् अनुभवामः, यदि जगत् सुखं ददाति चेत् अस्माभिः सुखस्य अनुभूतिः क्रियते इति कृत्वा तत्र आरोपः क्रियते यद् इदं जगत् सत्यम् अस्ति। किन्तु अत्र अस्माभिः अधिकः विचारः न कर्तव्यः, स च अस्माकं भ्रमः अस्ति यद् इदं जगत् सत्यम् अस्ति, किन्तु एतत् जगत् परिवर्तनशीलम् अस्ति इति कृत्वा अधिकः विचारः मास्तु। अयमेव विचारः अस्माभिः दृढीकर्तव्यः वर्तते यत् ब्रह्म सत्यं जगत् मिथ्या, जीवो ब्रह्मैव नापरः। अस्तु।
कालः जातः इति कृत्वा अयं जनः धन्यवादपुरस्सरम् अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ